यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य सदस्याः अद्य अस्माकं सप्त-अशीतितमं व्याख्यानम् अर्वाचीनकाव्यस्य उपरि अस्मिन् क्रमे अस्माभिः सह संयुक्ताः सन्ति अस्माकं प्रियतमाः कनिष्ठ भ्रातृकल्पाः सबं सदनिकान्त महाविद्यालयस्य संस्कृत विभागीयः अध्यक्षाः आचार्य गगनचंद्र दे महोदय तेषामपि व्याख्यानं यस्य उपरि भविष्यति प्रायशः कुत्रापि सा पृष्ठा न उन्मोचिता। अस्माकम् उत्कलस्य वरपुत्राः संस्कृतस्य कृते दत्तप्राणाः दिवंगताः अत्यंत उत्साहिनः आचार्यः जयंत पाणिग्राही महोदयः। जयंत पाणिग्राही महोदयानां कृतिषु गवेषणाधारा इति विषयमुदीकृत्य व्याख्यानं भविष्यति। भगवत्याः शारदाम्बिकायाः प्रसादात् वयं सर्वे संस्कृतस्य प्रचारं प्रसारं तथा पोषणं कर्तुम् अद्य सक्षमः। अद्य मातृदिवसः अतएव विश्व मातृदिवसे मातॄणां कृते स्वतंत्र श्रद्धांजलिः। अपि च अस्माकं सर्वेषामेव प्रियतमः आचार्यः गजेन्द्र पंडा महोदय गुर्जर प्रदेशस्य अहमदाबाद नगरे कार्यरताः आसन्। संपूर्ण विश्वे संस्कृतस्य प्रचाराय प्रसाराय बहु उद्यमं कृतवन्तः। ते तु दिनद्वयात् प्रागेव दिवंगताः। तेषां कृते अपि वयं तावत् श्रद्धाञ्जलिं ज्ञापयामः। तेषाम् आत्मनः सद्गतिरस्तु इति विचारयामः च। तदर्थम् आचार्याणां हरेकृष्णपति महोदयानाम् आगमनानन्तरं वयं सर्वे एकनिमेषात्मकं सुखकालं पालयिष्यामः। अद्य अस्माभिः सह संयुक्ताः सन्ति वरिष्ठाः आचार्याः प्रमोदचन्द्र मिश्रवर्याः। ये तु सर्वेषां कृते मङ्गलमस्ति आगतवाक्यं च उपस्थापयिष्यन्ति। आचार्यः प्रशान्तकुमार महला महोदयः संस्कृतस्य मूर्धन्यभूताः विद्वांसः काव्यशास्त्रे व्याकरणशास्त्रे च अप्रतिहता गतिः। आचार्याणां हेतु संयोजकाः दुर्गाशरणरथ महोदयाः आचार्याः शृङ्गेरी प्रदेशतः एव समागताः सदा सर्वदा अस्माकं कृते वैदिकमङ्गलाचरणमाध्यमेन मङ्गलम् आचरन्ति। विश्वनाथ महातमहोदयः दिल्ली प्रदेशतः एव समागता अस्ति। टेक्निकान् वर्तते। अतः आचार्य हरेकृष्णपति महोदयाः समागताः सन्ति। तर्हि अहमादौ प्रथमपर्याये दुर्गाशरणरथ महोदय मनोरुन्धे मङ्गलवाक्यम् उपस्थापयति। तदनन्तरं
शोक प्रस्तावं स्थाप्य वयं तावत् चैतन्यवशात्मकं शोकं पालयिष्यामः। तदनन्तरं द्वितीयपर्याये द्वितीयघटे आलोचनं भविष्यति। इदानीं दुर्गाकर्णरथ महोदयः सम्प्रार्थ्यन्ते यत् वैदिकमङ्गलवाक्यम् उपस्थापयतु। श्री गुरुभ्यो नमः। हरिः ओम्। विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आशुव। नमो विल्मिने च कवचिने च नमो वर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्धव्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिणे च शुधिमते च नमः श्रुताय च श्रुतसेनाय च नमो नादेयाय च वैशन्ताय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। हरिः ओम्। अस्तु तर्हि इदानीं प्रथमघटे आचार्यः हरेकृष्णसत्पति महोदयाः सन्ति। तेषाम् आदेशानुसारेण एव वयं सर्वे एकनिमेषात्मकं 1 मिनिट् एव गजेन्द्र पंडा महोदयानाम् अमरात्मनः सद्गतिनिमित्तं प्रार्थनां करिष्यामः। अस्तु प्रारभ्यते। हरिः ओम्। अस्तु तर्हि अत्रैव प्रथमपर्यायस्य परिसमाप्तिर्भवति। हरि ओम् शान्ति। ओम वायुवनिलं प्रथममृतम् ओम कृतस्मर कृतस्मर कृतोस्मर कृतं स्मर कृतोसर कृतं स्मर। ओम शान्तिः शान्तिः शान्तिः। इदानीं द्वितीयघटस्य एव प्रारम्भः भविष्यति। अहम् अनुरुन्धे प्रशान्तकुमार मोहला महोदयः कार्यक्रमम् अग्रे सारयन्तु। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। परिमान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः आचार्याः भारतमातुः योग्यपुत्रेषु अन्यतमः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरेकृष्ण सत्पति महोदयाः ये भवन्ति अस्य कार्यक्रमस्य सभापतयः येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति तेषां चरणकमलयोः कार्यक्रमस्य प्रारम्भे नतिततिः विनिवेदयामि। भवन्तः सर्वे जानन्ति अपरे जे अस्माकं गुरवः
श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः साहित्य शास्त्रेषु अलंकार शास्त्रेषु वैद्यक शास्त्रेषु च कृतभूरि परिश्रमाः आचार्याः प्रमोद चंद्र मिश्र महोदयाः ये भवन्ति तलस्पर्शिणः विद्वांसः कवि कोकिलाः येषां विशिष्टा शैली भवन्तः प्रति रविवासरं शृण्वन्ति ते कविता माध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति ते अपि अस्माकं समेषां प्रातस्मरणीयाः गुरवः इति हेतोः कार्यक्रमस्य प्रारम्भे तेषां चरणकमलयोः प्रणतिततिः विनिवेदयामि। पुनश्च अद्य ये अस्माकम् आधारपुरुषाः सन्ति ते भवन्ति मम ज्येष्ठ भ्रातृकल्पाः गगन चंद्र दे महोदयाः एसोसिएट प्रोफेसर पीजी डिपार्टमेंट ऑफ संस्कृत सबंग सजनीकांत महाविद्यालय पश्चिम मेदिनीपुरे अवस्थितस्य सबंग सजनीकांत महाविद्यालये स्नातकोत्तर संस्कृत विभागे इमे भवन्ति आचार्याः। अद्य तेषाम् आलोच्य विषयः वर्तते पंडित जयंत पाणिग्राही कृतिषु गवेषणाधारा। पंडित जयंत पाणिग्राही भवन्ति गगनचंद्र दे महोदयानां गुरवः। साहित्य तेषां बहवः गुरवः सन्ति, व्याकरण गुरवः, साहित्य गुरवः, दर्शन गुरवः, बहवः गुरवः सन्ति जेभ्यः इमे अस्माकम् आधारपुरुषाः विद्याध्ययनं कृतवन्तः। तेषु जयंत पाणिग्राही भवन्ति तेषां साहित्य गुरवः। तत्र अस्माकम् आधारपुरुषाणां बहुभ्यः कृतयः सन्ति। तत्र गगनचंद्र दे महोदयः इदानीं यावत् बहूनां ग्रन्थानां सम्पादनं कृतवन्तः। तेषु सम्पादितेषु ग्रन्थेषु तिलोत्तमा, जनयित्री, मातृच्छाया, मनीषा भवति संस्कृत शोधपत्रिका, विश्वायनम्, एतदतिरिक्तं पितृमहिमा पितृतत्वाधारितं पुस्तकम् इदं, श्रीनिवास पद्यावली, श्रीनिवास दे भवन्ति एतेषाम् अस्माकम् आधारपुरुषाणां पितृचरणाः। एषां परिचय विषये किं वा अहं कथयामि, ते भवन्ति अत्र अस्माकं समेषां परिचिताः इति हेतोः महत् सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र संयोजिताः सन्ति। तेषां मुखारविन्दात् वयं शृणुमः पंडित जयंत पाणिग्राही कृतिषु गवेषणाधारा इति हेतोः कार्यक्रमस्य प्रारम्भे तेषामपि अहं स्वागतं करोमि, साधुवादं ज्ञापयामि। भवन्तः जानन्ति अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः ते छात्राणां कृते दत्तप्राणाः सन्ति। कथं छात्राणाम् उपकारः भविष्यति, छात्राः कथं नूतनं विषयं जानेयुः, तदर्थं ते सदैव यतमानाः सन्ति। उत्कलप्रदेशे भवतु वा उत्कलप्रदेशात् बहिः भवतु, भारतवर्षे यस्मिन् कस्मिन् राज्ये तत्र के विद्वांसः तेषां काः कृतयः सन्ति, एतत् सर्वम् अन्विष्य प्रति रविवासरं तद्विषयकं विद्वांसम् आहूय अत्र कार्यक्रमम् उपस्थापयन्ति इति हेतोः तेषामपि अत्र कार्यक्रमस्य प्रारम्भे अहं साधुवादं कृतज्ञतां विनिवेदयामि। अपि च अस्माकं कनिष्ठ भ्रातृकल्पाः दुर्गाशरणनाथ महोदयाः शृङ्गेरी निवासिनः ते कार्यक्रमस्य प्रारम्भे प्रति रविवासरं तत्र कुत्रापि तिष्ठन्तु नाम कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ते वैदिकमङ्गलाचरणम् उपस्थापयन्ति इति हेतोः तेषामपि अत्र अहं स्वागतं करोमि। तर्हि भवन्तः जानन्ति यथा अस्माकं कार्यक्रमः अस्माकं सभापतीनां आशीर्वादेन प्रारभ्यते। तर्हि इदानीम् आगच्छन्तु अस्माकं गुरवः अस्य कार्यक्रमस्य सभापतयः आचार्यः हरेकृष्ण सत्पथि महोदयाः सन्ति। ततः प्राक् अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतीकर्तुम् अहम् इदानीम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोद चंद्र मिश्र महोदय। आचार्य।
चतुर्मुख मुखाम्भोज वनहंस वधर्मम मानसे राजतां नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः सर्वे विश्वविदिताः विद्वत्तल्लजाः अस्माकं परमं सौभाग्यं यत् व्यासश्री प्रायोजितस्य अर्वाचीन काव्य विवेचनस्य द्वितीय भागे तत्र 87तम व्याख्याने वयं समुपस्थिताः। अयि सुधी प्रवराः अद्य विषयः वर्तते पंडित जयंत पाणिग्राही कृतिषु गवेषणाधारा। अस्तु एवं भूतस्य विश्वविदितस्य व्यासश्री नामकस्य अनुष्ठानस्य जे अध्यक्षाः सन्ति आदौ वयं तेषां स्वागतं कुर्मः। जानन्ति भवन्तः संस्कृत जगति यदि आचार्य हरे कृष्ण शतपथी महोदयानं नाम कुत्रापि उच्चार्यते तत्र सर्वे परमानन्दम् अनुभवन्ति। तत्र कारणम् एकं यत् एवं भूतानां आचार्य प्रवराणां जा मनोहारिणी भाषण शैली सा तो अनन्या अद्वितीया। अस्माकं व्यासश्री नामकं अनुष्ठानम् अपि सम्प्रति विश्ववन्दितं वर्तते। तत्रापि कारणं येषाम् आचार्याणां सम्पर्कः। एते भवन्ति अस्माकम् अध्यक्षपादाः। अतः कार्यारम्भे तेषां विद्वत्शिरोमणीनाम् आचार्य हरे कृष्ण शतपथी महाभागानां अध्यक्षवर्याणां वयं स्वागतं कुर्मः। येषां संसर्गतो रम्या व्यासश्रीर्विश्ववन्दिता सादरं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। येषां संसर्गतः येषां सम्पर्कतः जनाः पृच्छन्ति अरे किमिदं व्यासश्री नामकम् अनुष्ठानं के तत्र सन्ति किं कुर्वन्ति। यदा तत्र ते अस्माकम् अध्यक्षवर्याणां नाम शृण्वन्ति तदा नमस्कारपूर्वकम् एवं भूतस्य अनुष्ठानस्य महनीयतां नतशिरसा स्वीकुर्वन्ति। अतः एतेषां सम्पर्कः संसर्गः एवं भूतस्य अनुष्ठानस्य परमान् शोभां जनयति। सर्वेषां विदुषां मनसि परमानन्दं सृजति। तेषां वयं स्वागतं कुर्मः। येषां संसर्गतो रम्या व्यासश्रीर्विश्ववन्दिता सादरं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। अनुष्ठानमिदं सम्प्रति सुसमासम्पन्नं विराजते। तत्र कारणं किं? तत्र कारणरूपाः भवन्ति अस्माकं समन्वयकवर्याः बुद्धेश्वर षडङ्गिनः। ते निरन्तरं यतन्ते। पश्यन्तु भवन्तः प्रति रविवासरं साक्षात् चतुर्थे वादने कथं कार्यक्रमस्य प्रारम्भः स्यात् पुनश्च कस्यचित् नवीनस्य काव्यस्य काव्यनिर्मातुश्च पर्यालोचनं भवेत्। तदर्थं ये यत्नपराः सन्ति एवं भूतं कार्यक्रमं विश्वविदितं कर्तुं येषां महनीया समीहा तेषां बुद्धेश्वर षडङ्गिनां वयं स्वागतं कुर्मः। व्यासश्री सुसमावृद्ध्यै जेजतन्ते निरन्तरं सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। व्यासश्री सुसमावृद्ध्यै व्यासश्री इति अनुष्ठानस्य कथं सुसमावृद्धिः स्यात् तदर्थं जे जतन्ते इति मया प्रोक्तं। सम्प्रति एवं वक्तव्यं जे श्राम्यन्ति निरन्तरं जे निरन्तरं श्राम्यन्ति
ते भवन्ति बुद्धेश्वर षडङ्गिनः समन्वयकवर्ज्याः तेषां वयं स्वागतं कुर्मः येषां प्रचेष्टया प्रति रविवासरम् एवं संस्कृत भाषायाः अपूर्वं कार्यक्रमं श्रोतुं वयं समर्था भवामः। ते प्रोक्तवन्तः प्रारम्भे अद्य मातृदिवसः। तो जननी, संस्कृत जननी सर्वेषां जननी, अतः तस्याः कार्यक्रम दिवसः मातृदिवसे परमानन्ददायकः। तदर्थं तेषां वयं स्वागतं कुर्मः। व्यासश्री सुषमावृद्ध्यै ये श्राम्यन्ति निरन्तरं सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। वयं पश्यामः अत्र आधारपुरुषरूपेण अद्य विराजन्ते डॉक्टर गगनचंद्र दे महोदयाः। एते भवन्ति काव्यशास्त्र विनोदिनः, विवेकिनः, विचारवन्तः आचार्याः। अद्य तेषां मुखतः पंडित प्रवराणां जयंत पाणिग्राही महोदयानां महत्वं ज्ञास्यामः। अतः तेषां वयं स्वागतं कुर्मः। आधारपुरुषाणां डॉक्टर गगनचंद्र दे महोदयानां शतां गगनचंद्राणां काव्यशास्त्र विनोदिनां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। व्यासश्री ज्ञानमण्डपे वयं तेषामेव स्वागतं कुर्मः। पुनश्च अद्य जे संयोजनां कुर्वन्ति ते प्रशांत कुमार महला महोदयाः। प्रति रविवासरं तेषां संयोजना कौशलं वयं पश्यामः। परमोत्साहेन ते कार्यमिदं सञ्चालयन्ति। अतः तेषां स्वागतं विनिवेद्यते। संयोजक धुरीणानां प्रशान्ताक्ष सुमेधसां स्वच्छाहं स्वागतं कुर्वे व्यासश्री शुभ संसदि। केवलं एतत् न, समग्रे भारतवर्षे जे संस्कृत विद्वांसः सन्ति, विश्वविदिताः संस्कृत प्रेमिणः, तेषाम् उपस्थितिः अपि अत्र जायते। विश्वविश्रुतानां विदुषां समुपस्थितिः अस्मिन् कार्यक्रमे प्रति रविवासरं यथा कालं वयं पश्यामः। अतः तेषां वयं स्वागतं कुर्मः। उपस्थितानां सर्वेषां विदुषाम् उपस्थिता ये विबुधाग्रगण्या साहित्य विद्यामृतपानमत्ताः। साहित्य विद्यायाः यत् अमृतम् अस्ति तत् अमृतस्य पानाय एते मत्ताः विद्वांसः समायान्ति। सुस्वागतं स्वागतमत्र तेषां प्रज्ञा प्रभामण्डलमण्डितानाम्। एतेषां विद्वद्वराणां वयं स्वागतं सुस्वागतं सर्वेषां समुपस्थितानां विद्वत्तल्लजानां कुर्मः। जयतु भारतं, जयतु संस्कृतम्। वयं कृतकृत्याः भवतां स्वागतवचनेन वयम् अत्र जे सर्वे उपस्थिताः भवामः, वयं सर्वे प्रफुल्लिताः, आनन्दिताः, उत्साहिताः। भवतां स्वागतवचनम् अस्माकं पथप्रदर्शकम् इत्यत्र नास्ति सन्देहस्य लेशः। इति हेतोः व्यासश्री परिवारपक्षतः भवतां कृते पुनः एकवारं प्रणमाञ्जलिः विनिवेदयामि। तर्हि इदानीम् अस्माकं सभापतयः येषाम् अनुप्रेरणया, येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति, ते भवन्ति अस्माकम् आचार्याः प्रातस्मरणीयाः हरिकृष्ण सत्पथि महोदयाः। इदानीं महोदयाः आचार्याः सम्प्राप्यन्ते। आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं रहस्यं विषये किञ्चित् उपस्थापयन्तु आचार्य। धन्यवादाः। सर्वेभ्यः नमो नमः। सर्वेभ्यः
व्यासश्री परिवार पक्षतः स्वागतम् अभिनन्दनं विनिवेदितवद्भ्यः अस्माकं प्रियसुहृद्भ्यः सहृदय शिरोमणिभ्यः आशुकविभ्यः आलंकारिकशेखरेभ्यः प्रोफेसर प्रमोद चंद्र मिश्र महोदयेभ्यः व्यासश्री परिवार पक्षतः स्वागतं सुस्वागतम् अभिनन्दनं शुभाभिनन्दनम् अभिवादनं च विनिवेद्यन्ते। सुहृदः अद्य ये उपस्थिताः तेभ्यः सर्वेभ्यः पुनरेकवारम् अभिनन्दनं विनिवेद्य अद्य अस्माकम् अधिवेशनस्य प्रथमपर्याये अस्माकं कर्णधारेण बुद्धेश्वर षडङ्गी महोदयेन सूचना प्रदत्ता यत् अस्माकं सर्वेषां सहृदयाः प्रियसुहृदः गजेन्द्र भवन्तः जानन्ति अस्माकं मनसि कियान् आघातः भवति। गजेन्द्र पंडा महोदयः अस्माकं सर्वेषां सुपरिचितः भवति। अतीव भद्रः नम्रः संस्कृत भाषा प्रचारकः महान विद्वान् अतीव बन्धुवत्सलः उत्कलयः सन् अपि गुर्जर प्रदेशं गत्वा भारतात् बहिः अपि गत्वा संस्कृत वाङ्मयस्य तथा भारतीय संस्कृतेः संस्कृत भाषायाः महान्तं प्रचारं कृत्वा भारतवर्षस्य गौरवं संवर्धितवान्। अयमेव अत्र ये व्यासश्री परिवारस्य सदस्याः समवेताः ये च संयुक्ताः प्रायशः सर्वैः सार्धं तेषां सम्पर्कः भवेत्। अतीव उत्साहिनः भवन्ति। बहुवारम् अमेरिका देशं गत्वा तत्र संस्कृतस्य लण्डन् गत्वा तत्र संस्कृतस्य प्रचारं प्रसारं कृतवन्तः। अतः एकः उत्कलयः प्रवासे स्थित्वा उत्कलस्य गौरवं वर्धितवान् तथा भारतवर्षस्य शीलमपि उन्नतं कृतवान्। तादृशः बन्धुवत्सलः अस्माकं सर्वेषां भ्राता गजेन्द्र पंडा महोदयः। तस्य आकस्मिक वियोगः अस्माकं सर्वेषां कृते दुःखदायकः। समग्र संस्कृत वाङ्मयस्य कृते या क्षतिः सञ्जाता सा अपूरणीया एव भवति। गजेन्द्र पंडा महोदयः अस्माकं सविधे नास्ति, मर्त्यमण्डले न विद्यते इति विषयः कदाचित् अपि विश्वस्तुम् अस्माभिः न शक्यते। अयम् अविश्वसनीयः संवादः, आकस्मिकः वियोगः भवतु। प्रकृतिः कदा अस्माकं कृते मधुरा भवति कदा च क्रूरा भवति। जीवनं तु सुख दुःख सम्मिश्रितं भवति। प्रकृतेः अयं क्रूरतमः हस्तः एव अद्य गजेन्द्र पंडाम् अस्मभ्यः नीत्वा अस्माकं कृते तद्दुःखं कदाचित् अपि वाचा वर्णयितुं न शक्यते। भगवतः जगन्नाथस्य करुणया तस्य आत्मनः सद्गतिर्भवतु। सः यत्र कुत्रापि विद्यते तत्र स्थित्वा अस्माकं कृते आशीर्वादं प्रयच्छतु। वयं तु चिन्तयामः सः सूक्ष्म शरीरेण अस्माभिः सार्धं विद्यते। भगवतः वैकुण्ठधाम्नि स्थित्वापि देव भूमौ स्थित्वा
देवता धामनि एव स्थित्वा देवभाषायाः प्रचारं तत्रैव स करिष्यति इत्यत्र संशयः नास्ति। तस्य कृते अहं प्रणामाञ्जलिं विनिवेदयामि। सुहृदः, अद्य तु भवति अस्माकं शिवावतारस्य भगवतः जगद्गुरुः आचार्य शङ्करस्य जयन्ती महोत्सवः। शङ्करः भवति ज्ञानमूर्तिः। समग्रमर्त्यमण्डले सः भगवतः शिवस्य अवताररूपेण ज्ञानस्य प्रतिमूर्तिरूपेण जन्मलाभं कृत्वा न केवलं भारतवर्षम् अपितु समग्रं विश्वं स्वकीय विदुषा स्वकीय तत्त्वेन स्वकीय ब्रह्म ज्ञान अद्वैत तत्त्वेन समग्रं विश्वमेव चमत्कृतं विस्मयाभिभूतं कृतवान्। सः शङ्करः बहुनां ग्रन्थानां प्रणेता। अष्टवर्षे चतुर्वेदान्, 12 सर्वशास्त्रकृत्, 16 कृतवान् भाष्यं, 32 मुनिरभ्यगात्। सः अष्टवर्षे चतुर्वेदान्। यदा सः 8 वर्षवयस्कः बालकः आसीत् तस्मिन् समये विश्वस्य विस्मय बालकः सञ्जातः चतुर्णां वेदानामेव कण्ठस्थीकरणं कृत्वा न भूतो न भविष्यति एवं भूतः केवलं ज्ञानदातुः और ज्ञानमिच्छेत्तु शङ्करात् शङ्करस्य सः प्रतिमूर्तिः। एतदर्थम् 8 वर्षे चतुर्णां वेदानां कण्ठस्थीकरणं कृतवान्। 12 सर्वशास्त्रकृत्। यदा सः 12 वर्षवयस्कः आसीत् तस्मिन् समये सर्वेषां शास्त्राणां सः रचनां कृतवान्। तेषां तैः विरचितानां शास्त्राणां संख्या प्रायशः 300 भविष्यति। 300 शास्त्राणां रचना केवलं 12 वर्षाभ्यन्तरे तैः कृता। अन्यतमः विस्मयः विश्वस्य 16 कृतवान् भाष्यम्। यदा सः 16 वर्षवयस्कः आसीत् तस्मिन् समये सः भाष्यं विरचितवान्। कस्य उपरि भाष्यं? ब्रह्मसूत्रस्य उपरि भाष्यं। कः ब्रह्मसूत्रस्य एव प्रणेता? यस्य नाम्ना अस्माकं परिवारः नामितः सः भवति। नमोस्तुते व्यास विशाल बुद्धे फुल्लारविन्दायतपत्र नेत्र जेन त्वया भारत तैलपूर्णः प्रज्वालितः ज्ञानमय प्रदीपः। येन ज्ञानमय प्रदीपः विश्वस्मिन्नपि विश्व प्रज्वालितः अज्ञानस्य अंधकारः येन ज्ञानदीपेन दूरीभूतः। सः भगवान् व्यासः अचतुर्वदनो ब्रह्मा द्विबाहुरपरो हरि अभाललोचनः शंभो और भगवान् बादरायणः। औ भवन्तः जानन्ति 16 वर्ष वयस्कः अयं विस्मय बालकः यदा ब्रह्मसूत्रस्य व्यास विरचितस्य ब्रह्मसूत्रस्य उपरि भाष्य रचनं ब्रह्म भाष्यम् अद्वैत भाष्यमेव विरचितवान् तदा तस्य आयुः एव समाप्तव्यम् आसीत्। आयुः तस्य आयुः जन्म समये 16 वर्षवयस्कः 16 वर्षाणि एव आसन्। किन्तु ब्रह्मसूत्र रचनानन्तरं यदा हिमालये व्यासेन सार्धं सः मिलितः अभवत्। व्यासेन सार्धं सः ब्रह्मसूत्रस्य उपरि 7 दिनानि यावतेव एकस्य सूत्रस्य उपरि शास्त्रार्थं कृतवान्। तदा भगवान् व्यासः सन्तुष्टः सञ्जातः। यदा व्यासः ज्ञातवान् यत् शिवगुरुः तस्य पिता शङ्करस्य पिता सः काङ्क्षितवान् यत् मम पुत्रः अल्पायुः भवतु किन्तु महान् ज्ञानी पण्डितः अस्तु। अतः तस्मिन् समये तस्य आयुः 16 वर्षाणि इति निर्धारितानि आसन्। किन्तु
परवर्तिनि काले व्यासस्य महिमना सन्तुष्टः व्यासः एव तस्य आयुर्वर्धनं कृत्वा सः 32 वर्षाणि यावत् जीवेत् इति आशीर्वादं प्रदत्तवान्। अतः 32 मुनिरभ्यगात् सः एव व्यासः, यः मनुष्याणां सर्वविधं कल्याणं कर्तुम् अकर्तुं च समर्थः। सः कल्याणकारी एव भवति। सः यः मृतः भवति, मृतस्य कृते सञ्जीवनीं प्रदातुं यस्य क्षमता अस्ति, सः एव भगवान् व्यासः। भवन्तः सर्वे एव भवन्ति धन्याः जप्त व्यासश्री परिवारस्य भवन्तः सर्वे सदस्याः। व्यासस्य नामोच्चारेण मनुष्याः दीर्घायुषः भवन्ति, आयुर्वृद्धिर्भवति, मनुष्याणां यशोवृद्धिर्भवति, मनुष्याणां बलवृद्धिर्भवति। कुतः? व्यास द्वारा विरचितानां सर्वेषां शास्त्राणाम् एकमात्रमेव उद्देश्यम् आभिमुख्यम्, यत् तेषां शास्त्राणाम् अध्ययनेन मनुष्यस्य आयुर्वृद्धि, शक्तिवृद्धि, बलवृद्धि, विद्यावृद्धि, ज्ञानवृद्धिरेव भवति। भगवान् शङ्करः मातृशक्तेः उपासकः। यद्यपि सः अद्वैत परं ब्रह्मणः एव प्रवर्तकः, अद्वैतवादस्य प्रवर्तकः, ब्रह्मणः एव साक्षात्कारं कृत्वा समग्रं विश्वम् अद्वैतदर्शनं प्रदत्तवान्, तथापि सः मातृभक्तः, मातृशक्तेः उपासकः। तेन उक्तं, जगदम्ब विचित्रमत्र किं परिपूर्णा करुणास्ति चेन्मयि अपराध परम्परावृतं नहि माता समुपेक्षते सुतम्। अद्य अस्माकं परमं सौभाग्यं यत् न केवलं शंकर जयंती महोत्सवः अस्माभिः पाल्यते, व्यासश्री परिवारे वयं स्थित्वा व्यासस्य स्मरणं कुर्मः, अपि तु अद्य मातृदिवसः। मातृशक्तेः वन्दनम् अस्माभिः अद्य कर्तव्यं प्राथमिकतया। सर्वस्मिन् समये मुहूर्ते एव मातृशक्तेः वन्दनम् आचार्य शङ्करः कृतवान्। मातुः यदा निधनं सञ्जातं कालाढ्यां सन्न्यासधर्मे स्थित्वापि आचार्य शङ्करः शास्त्राणां परम्परां त्यक्त्वा कालाडि मध्ये प्रविश्य मातुः अन्त्येष्टिक्रियायां योगदानं कृत्वा श्राद्धादिकं समाप्य पुनः आगत्य सन्न्यासधर्मं गृहीतवान्। धर्मशास्त्र परंपरा विरोधी अयं विषयः, तथापि मातृशक्तेः सविधे शास्त्राणाम् अर्थः एव तुच्छः भवति इति भगवता शङ्कराचार्येण प्रतिपादितम्। अद्यतमाः ये आधारपुरुषाः भवन्ति, डॉक्टर गगनचन्द्र दे महोदयाः, ते भवन्ति मातृभक्ताः। जनयित्री काव्यं मया पठितम्, अतीव शोभनं काव्यम्। अतः मातुः परम पावन चरण तले श्रद्धा निवेदन पुरस्सरं तेन दत्त ललित ललितं मधुर मधुरं काव्यं विरचितं। तत् काव्यमेव सूचयति ते कियन्तः सहृदयाः, तेषां गुरवः जयंत पाणिग्राही महोदयाः, मम सुहृद्वराः, नरेन्द्रनाथ संस्कृत महाविद्यालयस्य साहित्य विभागस्य अध्यापकाः, छन्दोबद्ध कवितां लिखित्वा च सर्वत्र एव यशस्विनः परिचिताः सुविदिताः अभवन्। योग्यतमानां गुरूणां योग्यतमाः छात्राः ते महोदयाः। जनयित्री काव्यस्य कर्ता डॉक्टर गगनचन्द्र दे महोदयः अद्य अस्माकम् आधारपुरुषः। ते कथयिष्यन्ति अन्यतमानां मातृभक्तानां संस्कृत मातृ उपासकानां जयंत पाणिग्राही महोदयानां काव्य परंपरायां रचनासु जा गवेषणाधारा प्रचलति अथवा प्रचलिष्यति तद विषये मार्गदर्शनं करिष्यति गगनचन्द्र दे महोदयः।
हृदः आगच्छन्तु सर्वे वयं शृण्मः काव्यधारा सर्वथा एव अमृतधारा भवति यथा अस्माकम् आशु कवयः एव उक्तवन्तः। काव्यद्वारा समग्रं विश्वम् अमृतायनं विश्वस्य अमृतायनं सम्भवति विश्वम् अमृतायमानं भवति केवलं काव्यद्वारा। काव्यस्य द्वे एव संसारस्य वृक्षस्य द्वे एव मधुरे फले काव्यामृतरसस्वादः संगमः सज्जनैः सह। व्यासश्री परिवारेण सार्धं ये संयुक्ताः प्रति रविवासरं ये योगदानं कृत्वा आधार पुरुषाणां भाषणं शृण्वन्तः सन्ति ते तु धन्याः। तेषां काव्यामृतरसस्वादः भवति एकस्मिन् पार्श्वे, अन्यस्मिन् पार्श्वे सज्जनः संगमः सज्जनैः सह सत्संगः अपि भवति। जीवने द्वयमेव लक्ष्यद्वयमेव विद्यते। एकं लक्ष्यं भवति आनंद प्राप्तिः, अपरं लक्ष्यं भवति सत्संगः। काव्यद्वारा आनंद प्राप्तिः, काव्यश्रवण द्वारा, काव्य रचना द्वारा, काव्य परिशीलन द्वारा, काव्य अनुसंधान द्वारा। अतः भवन्तः सर्वे तादृशम् आनन्दं सकल प्रयोजनं मौलीभूतम् आनन्दमेव भवन्तः प्राप्नुवन्ति। पुनः प्रमोद मिश्र सदृशैः सज्जनैः सार्धं भवतां संगमः भवति। अद्य अहं पश्यामि मातृचरणाः सुनीली प्रभृतयः अपि अद्य सन्ति। अद्य पुनः तासां सर्वासां मातॄणां चरणकमलेषु मम श्रद्धा निवेदनं कृत्वा ये अद्य अस्माकं विद्यन्ते सहृदयाः अध्यापकाः आचार्याः प्रवीणाः तरुणाः सर्वेभ्यः पुनरेकवारं मम अभिनन्दनम् अभिवादनं विनिवेद्य पुनरेकवारं ये अनुसन्धातारः विद्यार्थिनः जिज्ञासया योगदानं कृत्वा न अस्मान् कृतार्थयन्ति न संस्कृत वाङ्मयं कृतार्थयन्ति, ते तु आत्मनः कृतार्थयन्ति, ते आत्मनः उपकारं साधयन्ति। तेभ्यः सर्वेभ्यः शुभाशीर्वादं शुभकामनाः विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः अद्य भवन्तः शङ्कराचार्यस्य जन्म जयन्ती विषयम् अस्मान् स्मारितवन्तः। शङ्कराचार्यस्य दर्शनं, शङ्कराचार्यस्य पाण्डित्यम् अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः इति हेतोः अत्र वयं सर्वे धन्याः कृतकृत्याः। पुनः एकवारं व्यासश्री परिवारपक्षतः भवतां चरणकमलयोः प्रणतिततिः विनिवेदयामि। तर्हि इदानीं समयः सञ्जातः। अत्र बहवः विद्वांसः उपस्थिताः सन्ति, साग्रहेण श्रोतुम् इच्छन्ति। अस्माकम् आधारपुरुषाः गगनचन्द्रदेव महोदयाः ये भवन्ति उत्कलीयाः, तेषां मुखारविन्दात् अद्य वयं शृणुमः तत्र जयन्तपाणिग्राही महोदयानां तत्र काव्यकृतिषु गवेषणाधारा। इमे गगनचन्द्रदेव महोदयाः तत्र बहु सम्मानेन अपि सम्मानिताः सन्ति। तत्र संस्कृत संभार इति सम्मानेन लोकभाषा प्रचार समिति पक्षतः सम्मानिताः सन्ति। संस्कृत चन्द्र इति सम्मानेन जगदा सत्संग पाल्पाडा महाविद्यालयस्य संस्कृत विभाग पक्षतः अपि इमे सम्मानिताः सन्ति। अहो भाग्यम् अस्माकम् आधारपुरुषाः गगनचन्द्रदेव महोदयाः इदानीम् अनुरुध्यन्ते, ते तेषां विषयम् उपस्थापयन्तु इति। आचार्यः। सर्वेभ्यो नमो नमः। जानन्ति भवन्तः अद्य जगद्गुरु श्री शंकराचार्यस्य पवित्र जन्मतिथि तथा विश्व मातृत्व दिवसः। अतः आदौ शंकराचार्यं प्रणम्य तथा गुरुजनानां प्रणमाञ्जलिं विनिवेद्य मदीया सरस्वती उपस्थापयिष्यामि। आकर्ण्य क्षमन्ते भवन्तः। श्रुति स्मृति पुराणानां मालयं करुणालयं नमामि भगवत्पादं
शंकरं लोक शंकरम् श्री वाल्मीकि हलायुधौ हरिहर रत्नाकर बिल्हण कृष्णानंद धनेश्वरो जय रथ सोमेश्वर भारवी भट्टी श्रीधर कालिदास विनया माघास्व घोषो पुनः निःशेषेण अनुकाव्य शास्त्र कुशला कुर्वन्तु न मंगलम् दोषाज्ञं प्रतिभान्वितं शतपथीं कर्माख्यमं भगपतिं प्राज्ञं श्रील प्रमोद चंद्र विबुधं लब्ध प्रतिष्ठं कविं श्री बुद्धेश्वरा प्रशांत महला कार्यक्रमे संप्रतम सर्वानं संस्कृत सेवकान्तु गगन वंदे सदा सादरम् वैशाखे भविके दिवाकर दिने व्यासायने चालिते नव्या काव्य गवेषणा प्रवहमा नासोष्टु धाराधुना सर्वान् दिगि विजयान् सुपंडित वरान् नत्वा च पूज्यान् गुरून् वक्ष्याम्यद्य विधि जयन्त कृतिका येषु स्म पर्यवेक्षणा मुख्यभूद्भिः नरेन्द्रनाथ विदिते विद्यालये पंडितः षष्ठ संस्कृत सेवकश्चिरमभूत् बालेश्वरे मंडले तुष्ट राष्ट्रपति पुरस्कृति मदात् श्रीराज्यपालश्च वै तेषां पुण्यवतां जयन्त विदुषां श्रद्धाञ्जलिर्दीयते। मन्यमान्यः महामहिमशालिनः कविमूर्धन्यः सर्वतंत्र स्वतंत्रः काव्यरचना विक्रमादित्यः भारतमातुमौलिर्मुकुटहीरकः सार्वभौमः विश्वविश्रुतकीर्तयः महर्षि व्यासदेव प्राच्य विद्या गवेषणा केन्द्रस्य सभापतयः विविध विश्वविद्यालयस्य कुलपतिचरः गुरुचरणः आचार्य हरकृष्ण शतपथी महोदयाः कार्यक्रमस्य समुपस्थिताः अन्यतम महान्त विद्वांसः काव्य कल्हार कोश विकास विभाकराः कविता कामिनी कान्तः श्री जगन्नाथ संस्कृत विश्वविद्यालय से प्राचार्यचरः गुरवः प्रमोद चंद्र मिश्र महाभागः व्यासायन ट्रस्ट परिचालित शत व्याख्यानमालाया समन्वयकः संस्कृत सरस्वती सेवकः आशु कवयः ममाग्रजः सीताराम वैदिक आदर्श महाविद्यालय से आचार्यः बुद्धेश्वर षडंगी महोदयः कार्यक्रम शास्य संयोजकाः व्याकरण शास्त्र मूर्धन्या रायगंज विश्वविद्यालय से आचार्य ममानुजः प्रशांत कुमार महला महाभागः अस्मिन् सारस्वत महोत्सवे विविध प्रान्तेभ्यः समुपस्थिताः संस्कृत काव्य रसास्वादकः विद्वांसः विदुष्यः गवेषकः छात्रः छात्राश्च जानन्ति भवन्तः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य व्यासश्री परिवार प्रायोजितस्य शतकाव्य व्याख्यानस्य अर्वाचीन काव्य गवेषणा कार्यक्रमस्य सप्तास्ति व्याख्यानम् एतस्मिन् अवसरे समुपस्थितेभ्यः सर्वेभ्यः विद्वद्वरेभ्यः सादरं सानन्दं सश्रद्धं सविनयकं हार्दं हार्दं कार्तज्ञं विनिवेदयामि भक्ति प्रसूनाञ्जलिं च समर्पयामि। संस्कृत शोधार्थिनाम् उपकाराय पंडित जयंत कुमार पाणिग्रही कृतिषु गवेषणधारा इति विषयस्योपरि मध्य व्याख्यानं भवतां सविधे उपस्थापयामि। येषां सदिच्छया भव्यानुभावनया अनुशासनेन सुशासिता चाहम् उच्चशिक्षां समाप्य अधुना अध्यापन कर्मणि नियुक्तोऽस्मि। भवतां समीपे वक्तुं शक्नोमि तादृशी उदार हृदय मदीय साक्षात् गुरुदेवानां पंडित जयंत कुमार पाणिग्रही महोदयानां पदारविन्दः पुष्पाञ्जलिं विनिवेद्य चिरमाधमन्यं प्रकटीकरोमि।
बालेश्वर मंडल भोगराई ग्रामे प्रसिद्धे जय रामपुरिया लब्ध्वा जनिम श्री रघुनाथ वंशे जयंत नामना शुभजात एषा लब्धा जनिं ब्राह्मण वंश विस्मान् नधीत्य काव्यां कविकार मदक्ष्याम् स्वकार्यनिष्ठापि बलिष्ठ वाचा सम्मानिता राष्ट्रपति प्रमाणे। उत्कलस्य बालेश्वर मंडलांतर्गत जयरामपुर ग्रामे 53 वर्षस्य मई मासस्य 30 दिवसे अजनिशत महाभागः पार्थिव विग्रहं त्यक्त्वा इसे त्रयोविंशति दिने अष्टम्यां तिथु बृहस्पति दिने अपराह्न समये 20 अक्टोबर मासस्य अष्टम दिवसे दिवंगतः पाणिग्राही महोदयः प्रियवागस्थ नरेंद्रनाथ संस्कृत विद्यालयस्य प्रधान पंडित पदवीं तथा महाविद्यालयस्य अध्यक्ष पदवीं विभूषितवन्तः। संस्कृत साहित्य जगति महोदयानां काव्य निर्माण कला अप्रतिमा एव। नरेंद्रनाथ संस्कृत विद्यालयस्य प्रधान पंडित पदव्यां विराजमानैः पाणिग्राही महोदय संस्कृत शिक्षायाः बहुविधा उन्नतिः संविहिता। तत्र प्रियभागे संस्कृत महाविद्यालयस्य स्थापन विधौ तेषां योगदानम् अतुलनीयमेव। महाभागानां प्रेरणया महतोद्यमेन अनुष्ठानं प्रभुताम् उन्नतिं परिप्राप्नोति। तत्र स्वनामधन्यः पंडितमूर्धन्यः राष्ट्रपति पुरस्कार प्राप्तः श्रीमन्त पुण्डरीकाक्ष मिश्र महोदयाः महाभागस्य गुरुपादः। महाभागानां कृतश्रमः सहस्रश शिष्याः सम्प्रति भारतवर्षस्य विभिन्नेषु प्रान्तेषु विद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु च शिक्षादान कर्मणि संलग्नः सन्तः देववान्यः उन्नतिं साधयन्ति। तेषाम् अपूर्व शिक्षादान शैली छात्राणां मानसपटले समङ्कितः। संस्कृत क्षेत्रे तेषां समग्रं योगदानम् अभिलक्ष्य भारत सर्वकारस्य मानव संसाधन विकास मंत्रालय 2017 संवत्सरे शिक्षक दिवसे भारत वर्षस्य महामहिम राष्ट्रपति प्रतिभा पाटिल महोदयाभिः अनति साधारणी प्रतिभा पुरस्कृता। उत्तम शिक्षा दान हेतु उत्कल सर्वकारस्य विद्यालय गण शिक्षा विभाग पक्षतः 2017 संवत्सरे स्वतंत्रता दिवसावसरे राज्यपाल महोदय अपि संवर्धिता। बालेश्वर संस्कृत मंडलम परम सम्माननीयानां संस्कृति प्राणानां विद्या विनय विभूषितानां श्रीमतां जयंत पाणिग्राही महोदयानां कृते समर्पितं संवर्धना पत्रम्। महोदयः छात्रवत्सलः वाग्पटपः आशु विचारकः तीक्ष्ण बुद्धि संपन्नः कर्म कुशलिनः उत्तम शिक्षकः नीति कुशलः समाज सेवकः समाज संस्कारकः संस्कृत मातु सेवकः दक्ष प्रशासकः स्व आचरणेनैव सर्वं प्रमाणीकुर्वन्ति। महोदयः सच्चरित्र माध्यमेन अबाल वृद्धि समाद्रियन्ते पितृवचापि पूज्यन्ते सर्वे सुगुणाः तेषु परिपूर्णाः परिलक्ष्यन्ते। एतादृशं महान्तं पंडितं प्राप्य उत्कल निवासिनोऽपि धन्यधन्यः संजाता। अर्वाचीन काव्यकारः पाणिग्राही महोदय पादप शतकं तथा वाणी विलापं ग्रन्थद्वयं रचितवान्। बहुविधा कविताः तेन विरचिताः सन्ति परन्तु अधुनापि केचन अप्रकाशिताः वर्तन्ते। पादप शतकं नाम क्षुद्र संस्कृत गीतिकाव्यं 1996-97 शिक्षावर्षे लिखितं परन्तु
2002 तम वर्षस्य गुरुदिवसे प्रकाशितम् उत्कललिप्यां लिखितम्। अस्मिन् गीतिकाव्ये सप्तदशाधिक शतसंख्यकाः श्लोकाः सन्ति। वसंत तिलक छन्दसा रचित काव्यस्य अंतिमा पंक्तिः उपजाति छंद। क्षुद्र काव्ये अनुप्रास, विशेषोक्ति, विभावना, कारणमाला प्रभृति अलंकाराणां प्रयोगः दृश्यते। अखिलेऽस्मिन् संसारे प्रतिदिनं प्रतिमुहूर्तमपि प्रकाशन्ति परिवेशविद। यदि सुस्थ जीवन जगतः परिकल्पना चेत् उद्भिद जगतः संरक्षण परायणा भवेयुर्मानवा इति सर्वदा उपलब्धमपि कुर्वन्त्या बालवृद्ध वनिता। परन्तु प्रायः सर्वेषां चेतना स्वार्थान्धकार विलीना। सभा समितो भाषणाकार दीप्तमयी विराजते केवलं संरक्षकाः भक्षकाः भवन्ति। प्रकीर्ण सर्वकार्य नियमावली स्वेच्छासेवी संगठनस्य चेष्टा सकलापि जनचेतना जागरणा भावात् लुप्तप्राय। सर्वे वदन्ति संरक्षणार्थं कर्तुं पालनं न कुर्वन्ति इति कवेः मनोव्यथा। कवि पौरस्त्ये वदति नानाविधोद्भिद गणोऽस्ति समग्र विश्वे संख्या निरूपणमसंभव एव तेषाम् क्लेशा बह विविध वर्ग विभाजनं जान् नामानि जातु न च पूर्णतया श्रुतानि तस्माद् विविच्य च निजोत्कल भूमि जाता साधारणोद्भिदचयं बहुदृश्यमाना ज्ञात्वा कियदुपजगो विधिं प्रकीर्णां श्रद्धान्वितः सरल देव गिरा लिखामि। वृक्षाणां प्रकार भेदा तेषां उपकारिता औषधीय गुणाः इत्यादयः विशेष भावे वर्णिताः। यथा प्राचीन मानव गणा वनवासिनो जे पत्राणि बलकलचजानि वनस्पतीनां संगृह्य यत्नवसत कटिदेशे पार्श्वे लज्जा निवारण कृते परिधत्तवन्तम् वृक्षांशजातमवलम्ब्य तृणादिकं वा सज्जागतोपकरणानि विनिर्मितानि पर्याङ्किका भवति काष्ठमयं च खट्वा नानाविधं कटमिदं तृणगुच्छजातम् वृक्षाश्रया बहुविधा पशव विहंगा जीवन्ति कीटक पतंग सरीसृपाश्च तस्मात् गृहोद्भिदमयं सततं प्रतीति लौहादिभिस्तु यदि वास्ति गमप्यमात्रं नगण्यमात्रम्। कवि मध्य मध्ये आंग्ल भाषा आंचलिक भाषा संपदानां व्यवहार कुर्वन्ति। तथा आसन्द चौकी टुल टेबुल डेस्क बेंच पीठासनालमिरका खलु काष्ठ जाता कोदाल खड्ग छुरिका पनिकी कुठार शस्त्रादिमुष्टि सकलं तरुजातमेव दुग्ता तमाक्ष फिमकोकन गंजकानि तांबूल सेवन विधु मत धूम जापाने। वायु प्रदूषणं जगत रक्षा मानवानां समहरण संपर्के कवि वर्णयति। वायु प्रदूषणमिदं क्रियते त्रशान्तमस्याखिते क्षतिरत न कदाधिकाव्यम् वात्यां विरोधयति घञ्च वनं प्रवृद्धं रक्षां करोति जगतः परिपूर्ण सत्यम् क्लान्तः स्वकर्म निरतः श्रमिका विरगता दूरागता प्रखरताप सुधर्म जुगताम् निद्राकुलार्त पथिका क्षणिकं द्रुमाणां
छायां निसेव्य च भवन्ति हृत श्रमास्ते। दुख द्वारा अनायासेन धर्म काम अर्थ मोक्ष इति चतुर्वर्ग फल प्राप्ति भविष्यति इति कवि वदति। यथा धर्म पत्रं फलं च कुसुमं नवपत्रिका वा च्युतादि पल्लव चयं विविधा समीक्षा पूजादि कार्य सकलेषु सदोपयोगी धर्मार्थिनां प्रतिदिनं परिदृश्यते तान्। अर्थ प्राचीन संस्कृत वसात् प्रथमाश्रमेऽपि वेदादि शिक्षण विधौ जनतः प्रवृत्ता तस्मात् तदा गुरुकुले विपिने वसन्त्य वृक्षेषु वृत्तिगत निर्भरशीलकास्यु। अत्र कारणमाला अलङ्कारः तत्र परं परं प्रतिपदा पूर्वस्य हेतुना। अनन्तरं कामः आमोदमन्दमलयं कमनीयकान्ति नैसर्गिकीं हृदयहारकचारुशोभां सर्वत्र शान्तमधुरं परिवेशमेतत् संसृज्यते विदधति समाजसेवाम्। मोक्ष संसार सौख्य विमुखात् परमार्थकामान् ध्यान स्थितान् नियत मित्र जपो प्रयुक्तान् मोक्षार्थिनं निजतलाश्रयिण सुरक्षा कुर्वन्ति वै निशिदिनं सुविशाल वृक्षा। अंतिमे कवि निवेदयति ममानुरोध जनता समस्ता आबाल वृद्धा ननु सर्वकारां सेवार्थिना संगठना जनास्यु सजत्नवन्तस्तरुरक्षणाय फलेन विश्वे सुख शांति वृद्धि विराजितास्या करुणेश्वरस्य कल्याणदात्री प्रकृति स्वयं सा सृष्टे सुरक्षा भवितेति शाश्वत। तदा नरेंद्रनाथ विद्यालय परिसरे नारिकेल पुग च्युत पनस कष्ठिलादयः बहवः वृक्षाः आसन् येन पंडित पाणिग्राही महोदयानाम् अनुभव शक्ति पद्य वर्षारूपेण पादपशतकं काव्यरूपेण परिणतम्। अस्मिन् काव्ये माधुर्य गुणः वैदर्भिरीति तथा उत्साहत्वात् वीररसस्य प्राधान्यं दरीदृश्यते गवेषकानाम् उपकाराय भवति इति। अनन्तरं महाभागस्य अपरं गीतिकाव्यं भवति वाणीविलापम्। लिखन समय 1993 संवत्सर लिपि ओडिया प्रकाश काल 2002 गुरुदिवस छंद वंशस्थ विलम श्लोक संख्या 235। प्रोफेसर प्रफुल्ल कुमार मिश्र महोदय तदीय द कंटेम्पररी संस्कृत लिटरेचर पुस्तके लिखति पादपशतकं जयंत कुमार पाणिग्राही वाणी विलापम जयंत कुमार पाणिग्राही महोदयस्य व्यथानुभूति पूर्वक 35 श्लोकाः। कवि मुखबंधे लिखति संस्कृत श्लोक लिखन शैली विद किंच नाल्पमति पठित भाषा सेवा परायण तत्शिक्षोन्नतिर्भिलाषी परितो अवलोकयं जदा तदा दृष्टि पथारूढ़ा प्ररुद्यमाना सुरगिरेशा सर्वत उपहास्य उपेक्षिता च गुरुतरा संजता मानसी व्यथा अतः तद्दुःख दुर्दशावलीं लोकलोचनं समानेतुं यं मृषा प्रचेष्टा सा अपराधोऽस्मि चेत् क्षमार्हो मन्ये। अतः कृतो ममाक्षेपयितो नकं प्रति परिस्थिति केवलमत्र वर्णितां यथोपलब्धा खलु दृष्टिगोचरा निजानुभूतिर्न मृषा प्रकल्पनाम्। यत् लेखा येषां स्वार्थ विरोधिनी चेत् तदंशतः अवश्य इतः दृष्टि अपरावश्यक भागेषु निक्षिप्य
वाणी दुःख मोचन सहायकाश्च चेत् सज्जनः सच्चरण कमलेषु विलेपितः सकल शरीर कृत कृत्यः भविष्यमीति। अस्मिन् गीतिकाव्ये अनुप्रास उपमा विशेषोक्ति अनुमान प्रश्न समर्थ हेतु उत्तरादीनाम् अलङ्काराणां प्रयोगः दरीदृश्यते। अत्र माधुर्य गुण वैदर्भ्य रीति विलाप हेतु शोकः अनुशोचना स्थायी भावत्वात् करुण रस आर्य भूमौ स्वदशा निरीक्षणात् सति संस्कृत भारती विषादिता सा अधुना निराश्रया विह्वला भूत्वा दिवां विलापं करोति। संस्कृत भारती देव्याः मलिनां विशीर्ण कायां विमुक्त केशां अतिजीर्ण वेशकां गतार्ध जीवां पथसायिनीमिमाम् अवस्थां दृष्ट्वा कविः अस्थिरः यथा वर्णयति। अथार्य भूमौ स्वदशा निरीक्षणा विषादिता संस्कृत भारती सती दिवा विलापं प्रकरोति विह्वला निराश्रया राजपथावलम्बिनी विशीर्ण कायां मलिनां मंडिता विमुक्त केशामतिजीर्ण वेशकां गतार्ध जीवां पथसायिनीमिमां विलोक्य वाणी ममस्थिरोऽधुना महमस्थिरोऽधुना बहुक्षणं तत् श्रवणात् सुदुःखदं विलापमस्याननुवर्ण्यते मया परादजस्रं स्खलितात्र देखनि सबाष्पकण्ठं खलु गदगदायते। अर्थात लेखन समय मम लेखनी परात अजस्रम स्खलिता। कभी तत्कालीन उत्कल राज्ये भारतवर्षे वा संस्कृतस्य का अवस्था संस्कृत विद्यालयस्य महाविद्यालयस्य विश्वविद्यालयस्य पठन पाठन छात्र शिक्षक परिचालन समिति सर्वकार्य विधि व्यवस्था मनोभावना कीदृशी आसीत् तद्विषये लिखति। विद्यालयेषु स्वल्प संख्यकाः छात्राः सन्ति परन्तु तेषां कृते तादृशी सुविधा न विद्यते। छात्रावास नास्ति, खेलभूमि नास्ति, बालिकागृहम् इत्यादयः न सन्ति। क्वचित् विद्यालये एव दृश्यते प्रतिसंज्ञम् एकोऽपि छात्र न सन्ति। तत्र पंडितः शिक्षकः यथा विधानं प्रति कार्यवासरम् एव न गच्छति। सर्वकारः कथयति संस्कृत विद्यालये पठन पाठन न भवति, कर्मचारिणः वृथा वर्तनं लभन्ते। कवेः उक्ति सर्वकारः केवलं दोषः दर्शयति परन्तु निराकरणार्थं चेष्टा नास्ति। अनुसंधानं विना अंधवत् मंतव्यं ददाति। यथा प्रदर्श्य दोष न निराकृत मुना न कस्य चेष्टा परिवर्तन क्षमा न कोऽनुसन्धान परा अयन स्फुटे ददाति मंतव्यमसौ सदाज्ञवत्। निजुक्ति समय यत् विभेद भावस्य परिदृश्यते कवि अनुमान अलंकार द्वारा वर्णयति। यथा अनुमानस्तु विच्छित्य ज्ञानम काव्यस्य साधनात्। उदाहरण तत्र स्वतंत्रता स्यात् पठने नयेन निजुक्ति काले परिदृश्यते कियम् विभेद भावस्य तदेव कारणं जने समस्तैर्बहुधानुमीयते। संस्कृत पंडितं दृष्ट्वा विभिन्न सर्वकार्य कार्यालये नासिका कुंचनम करिष्यन्ति अधिकारिणः। सति हेतु फलाभावे विशेषोक्ति निगद्यते। विशेषोक्ति अलंकारस्य उदाहरणं यथा प्रसादिता संस्कृत भारती भवेत् विचिन्त्य लोके गठित धुनायति अनेक विद्यालयेव नूनतां नुमोदित सन् नुदान शून्यक। अस्माकं सभ्यता संस्कृति क्रमशः ह्रासः भवति। ध्रुवां परित्यज्य ध्रुवां निसेवते अतः पराभव अवश्यमेव। कवि कथयति विहाय पूर्णां निज पूर्व संस्कृतिं विलोक्य पाश्चात्य नवीन सभ्यताम्।
गृहीत शिक्षा व्यवहार वेशका जना भवन्ति यतदर्थमुत्सका कितु प्रसिद्धा निज संस्कृतिं तुज ध्रुवां परित्यज्य निसेवते ध्रुवां पराभव निश्चितमस्य विद्यते मरीचिका वारिजनापि वेत्किमुम्। अत्र अनुमान अलंकार। अंतिम क्षणे कवि वसंत तिलक छंदसा प्रकटिता मम भाषया सा श्रुत्वा सुता स्थिरोद्भन्न कदा भवेयुः मन्ये चिरं दृढतया विविधैरुपावै स्वदुःख नाशन कृते गुणिना सदास्यु माता स्थिरा भवकिया दिवसे सुदुःखं लुप्तं भविष्यति सुतेर्मम सा प्रतीति यत्क्लेशदा सुतगण जननीतिरेषा मोघास्ति चेत् जननी भू कृपया क्षमस्व। यदस्तु गवेषकानां कृते लाभदायक भवति इति मन्ये विश्वासं। नाहं साहित्यशास्त्र विशारदः तथापि प्रयासमात्रं करोमि। आकर्ण्य क्षमन्ते भवन्तः। महाभागस्य बहवः हस्तलिखित श्लोकाः सन्ति अधुना अप्रकाशिता। य गुरुपादानं पुत्र तपनेन सह वार्तालाप अभवत्। पाण्डुलिपि संगृह्य प्रकाशनार्थं प्रयासं करोमि इत्युक्त्वा विरमामि। नाहं सूरि सकल पद्य सुतत्वदक्ष श्लोकस्य मर्म विवृतौ न च वा समर्थ वाणी तथापि सफलं गगनाभिधेय दोषं करोति कृतिनः सुविचारयन्तु। सर्वेभ्यो नमो नमः। धन्यवादाः आचार्याः। भवन्तः सम्यक् जयंत पाणिग्राही महोदयानां मझिरे टिके आस फटोटा आसुनी बेस अस्तु अग्रेसर। धन्यवादाः आचार्याः। गगनचन्द्रदेव महोदयाः भवन्तः सम्यक् जयंत पाणिग्राही महोदयानां काव्यकृतिम् अत्र उपस्थापितवन्तः। भवताम् आलोचनावसरे कवीनां परिचय प्रदानावसरे भवन्तः उक्तवन्तः बालेश्वर मण्डले जयरामपुरे कवेः जन्म 1953 ख्रीष्टाब्दे मई मासस्य 30 तारिकायां कवेः जन्म। प्रियबाग नरेन्द्रनाथ संस्कृत विद्यालयस्य प्रधान पंडितरूपेण ते परिचिताः आसन्। प्रधान पंडित पदवीम् अलंचकार अस्माकं कविः पुण्डरीकाक्ष मिश्र महोदयाः जयंत पाणिग्राही महोदयानां गुरवः आसन्। 2007 ख्रीष्टाब्दे राष्ट्रपति पुरस्कारेण इमे पुरस्कृताः अभवन्। 2002 ख्रीष्टाब्दे राज्यपाल महोदयैः अपि सम्मानिताः इमे। छात्रवत्सलाः तीक्ष्ण बुद्धयः दक्ष प्रशासकाः समाज सेवकाः आसन् जयंत पाणिग्राही महोदयाः। तेषां काव्यद्वयम् इदानीम् उपलभ्यते। यद्यपि बहुनि काव्यानि तैः विरचितानि तथापि तत्र पादपशतकम् अपि च वाणी विलापम् एवं विधं काव्यद्वयम् इदानीम् उपलभ्यते। तत्र पादपशतकम् इति क्षुद्र गीतिकाव्यम् अस्ति। तत्र 2002 ख्रीष्टाब्दे तत्र काव्यमिदं प्रकाशितमस्ति। वसंत तिलक छन्दसा विरचितम् इदं काव्यम् उद्भिद रक्षणाय चेष्टा कथं कर्तव्या अस्मिन् काव्ये कवि सम्यक् रूपेण वर्णयति। अत्र सर्वे कथयन्ति वृक्ष संरक्षण विषये, परन्तु ते नियमान् न पालयन्ति। वृक्षाणाम् औषधीय गुणान् उपकारिताम् अत्र वर्णयति कवि। कवि मध्ये मध्ये आङ्ग्लभाषाम् आञ्चलिक भाषां च व्यवहरति तस्य काव्ये। वायु दूषणादि विषये वर्णयित्वा वृक्षः कथं तेभ्य दोषेभ्य
रक्षयन्ति अस्मान् अस्मिन् विषये तत्र कविः वर्णयति। धर्म अर्थ मोक्ष फल प्राप्तिः भवति वृक्षाणां संरक्षणे। अत्र माधुर्य गुणः वर्तते। अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। अपरं काव्यं भवति वाणी विलापम्। यद्यपि 1993 मध्ये लिखितम् आसीत्, परन्तु 2002 ख्रीष्टाब्दे प्रकाशितम् इदं काव्यं। वंशस्तविल छन्दसा 235 श्लोकेन निबद्धम् इदं काव्यम्। अनुप्रासः उपमा आदयः अत्र अलङ्काराः सन्ति। माधुर्य गुणः वर्तते, वैदर्भी रीतिः अस्ति, करुणः रसः अत्र प्राधान्येन दृश्यते। तत्र संस्कृत महाविद्यालयानां विश्वविद्यालयानां कीदृशी स्थितिः आसीत् तस्मिन् समये अस्मिन् विषये अत्र कविः वर्णयति। नियुक्तिकाले कथं विभेदो भवति, संस्कृतपण्डितान् दृष्ट्वा सर्वकारीयाः अधिकारिणः कथं नासिकाकुञ्चनं कुर्वन्ति, अस्मिन् विषये कवि सम्यक् रूपेण अत्र उपस्थापयति। अनुमान अलङ्कारेण वर्णितम् एतत् सर्वं कविना। अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। अत्र ये अस्माकं शोधछात्राः सन्ति, मार्गनिर्देशकाः सन्ति, ते यदि इच्छन्ति अस्मिन् विषये अपि ते गवेषणं कर्तुं प्रभवेयुः। छात्राः तत्र इदानीं वयं जानीमः कथं परिवेशस्य दूषणं भवति, प्रदूषणं भवति अस्माकं परिवेशः। अस्मिन् विषये कवेः या चिन्ता वर्तते सा चिन्ता नूनं हृद्या स्वागतयोग्या। यदि वृक्षाणां कथं संरक्षणं भविष्यति, नियमान् यदि वयं परिपालयामः तर्हि अस्माकं परिवेशः सम्यक् रूपेण सुरक्षितः भवेत् इति कवेः आशयः आसीत्। अतः भवतां कृते व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः अस्माकम् आमन्त्रणं स्वीकृत्य अत्र आगत्य अस्माकं छात्राणां ज्ञानवर्धनाय कारणम् अभवन् इति हेतोः व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अद्य अत्र बहवः विद्वांसः संयोजिताः सन्ति। तत्र तिरुपतितः अस्माकम् आचार्यः श्री ललिताराणी महोदयाः, गंगाधर मेहर विश्वविद्यालयतः डॉक्टर सुनेली देई महोदयाः, कुलदीप कुमार महोदयाः दिल्लीतः अस्माभिः सह संयोजिताः सन्ति। असम प्रदेशतः रुणिमा शर्मा महोदयाः तत्र संयोजिताः सन्ति। सुशान्त मंडल महोदयाः, अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदयाः अत्र उपस्थिताः सन्ति। एतद् अतिरिक्तम् अस्माकम् आचार्याः प्रमोद चन्द्र मिश्र महोदयाः, हरिकृष्ण सत्पति महोदया, अस्माकं प्रार्थनामस्याः गुरवः कार्यक्रमस्य प्रारम्भतः इदानीं यावत् संयोजिताः सन्ति इति हेतोः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। पुनः आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भवेत्, यदि काचित् सूचना स्यात् तर्हि अस्माकं समन्वयक महोदयान् अहम् अनुरुन्धे, ते कृपया अत्र सूचयन्तु। आचार्य। धन्यवादाः प्रशांत कुमार मोहला महोदयाः। शोभन शैल्या एव समालोचनायाः समालोचनं भवद्भिः कृतं। गवेषणाधारायाः इयमपि परम्परा वा अयमपि नियमः येषां विषयाणाम् आलोचनं जातम् अन्तिमपर्याये उपसंहाररूपेण तेषां सर्वेषाम् आहरणम् अपेक्षते। भवद्भिः सम्यक् एव उक्तं। वस्तुतः नवीन विषयाणामेव पर्यालोचनम् अस्माकं तु लक्ष्यम्। अत्र पश्यन्तु, जयंत पाणिग्राही इति विदुषः नाम प्रायशः बहुजनाः न जानन्ति, किन्तु तैः प्रदत्तं तथ्यम् अर्वाचीन गवेषणाधारायाः नवीनत्वम् एव दत्ते। यथा संस्कृतस्य अवस्था, संस्कृतस्य राजनीतिक व्यवस्था, अर्थनीतिक व्यवस्था, सामाजिक व्यवस्था, अर्थात संस्कृतं नीत्वा कथं राजनीति चलति, संस्कृतं नीत्वा जनाः कथं तिष्ठन्ति, संस्कृतज्ञानां कीदृशी दशा, संस्कृतं जनाः कीदृशं पश्यन्ति, कीदृशं च व्यवहरन्ति, एतेषु विषयेषु पर्यालोचना अपेक्षते। इदानीं तु गवेषणया तु तेषां विषयाणाम् उपस्थापनम्
अवश्यमेव कर्तव्यम्। किमर्थम् इति कृते परवर्तिनि पर्याये अस्माकं लक्ष्यमस्ति इंडियन नॉलेज सिस्टम इति विषयम् उल्लेखितं वयं तावत् शतव्याख्यानानाम् आयोजनं करिष्यामः। यत्र तु संस्कृतस्य प्रति विगतस्पृहा एव भारतस्य क्षतये कारणम् एतादृशं चिन्तनम् आगमिष्यति। यावत् कालपर्यन्तम् आत्मशुद्धिर्न भवति, यावत् कालपर्यन्तमेव देशभक्तिर्न भवति, यावत् कालपर्यन्तं स्व मातृसंस्थायाः मातृभूमेः या संस्कृतिरस्ति, या भाषा अस्ति, यत् साहित्यमस्ति, तस्य विकासः न स्यात् तावत् कालपर्यन्तं राष्ट्रं समृद्धं न स्यात्। एतादृशी चेतना, एतादृशम् आह्वानं जयन्तपाणिग्राही महोदयेन प्रदत्तम्। मम तु साक्षात् अभवत् बहुदिनात् पूर्वमेव। पुनश्च द्वितीयपर्याये परिवेश सुरक्षार्थं पादपं नीत्वा एव सम्यक् लिखितवन्तः। अतः गवेषकाः अवश्यमेव एतादृशान् विषयान् आहत्य तत्र तु सूक्ष्मेक्षिकया एव स्वकीयं गवेषणं कुर्वन्तु। परवर्तिनि पर्याये अस्माकं आचार्य रुणिमा शर्मा महोदय आगामिनि भानुवासरे दीपक शर्मा महोदयानाम् एव कृतिषु गवेषणाधारा इति विषये मुरलीकृत्य स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। रुणिमा शर्मा भगिनी अस्माकम् अत्रैव विद्यते। इदानीं तु शान्तिपाठस्य कालः समागतः। अतः आचार्याः उमाकान्तपण्डा महोदयः सम्प्रार्थ्यन्ते शान्तिमन्त्रम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरि ओम। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांतिरापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। अनम्यूट कुर्वन्तु। विश्वकल्याणार्थमेव प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। जयतु भारतं, जयतु संस्कृतं, जयतु व्यासायनं, जयतु अनुसंधानं, जयतु विज्ञानम्। अस्तु सर्वेभ्यः नमो नमः।